अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। दिल्ली विधानसभायां नियन्त्रक महालेखा परीक्षक प्रतिवेदन प्रस्तुत्या सम्बद्धां याचिकाम् अभिलक्ष्य दिल्ल्युच्चन्यायालयः अद्य कुर्यात् वादश्रवणम्। भाजपा इत्येतस्य दलस्य विधायकैः विहिता अस्ति याचिका एषा। दिल्ली निर्वाचन संगरे अद्य पुनरपि अवतरेत् योगी आदित्यनाथः। जेपी नड्डा अनुराग ठाकुर इत्येतौ समेत्य आप कांग्रेस इत्येतयोः दलयोः मुख्यप्रचारकाः अपि विशेषप्रचारार्थमत्र सन्नद्धाः। भारतमागतवान् इंडोनेशिया देशस्य राष्ट्रपतिः प्रबोवो सुबियांतो इत्येषः विदेश राज्यमंत्री पावित्रा मार्गेरिटा इत्यसौ विहितवान् तदीयं स्वागतम्। 67तमस्य गणतंत्र दिवसस्य स्ववसरे मुख्यातिथित्वं भजेत इंडोनेशिया राष्ट्रपतिः सुबियांतो इत्येषः। अन्ताराष्ट्रीय वार्तासु संयुक्त राज्य अमेरिका देशे ट्रम्प प्रशासनेन अचिरादेव उद्घुष्टः जन्माधृत नागरिकतावरोधकः आदेशः तत्रत्येन न्यायालयेन स्पष्टतः असंवैधानिकः उक्तः। अस्थायी प्रतिबन्धादेशं विरुध्य तावत् तत्रत्य न्यायालये कुर्यात् अभियाचनां राष्ट्रपतिः ट्रम्प इत्येषः। अथ क्रीडावार्तासु नोवाक जोकोविच इत्यसौ अल्कराज इत्येतं पराजित्य अद्य क्रीडेत् ऑस्ट्रेलियन ओपन इत्येतस्याः प्रथित टेनिस प्रतियोगितायाः उपान्त्यचक्रगतां स्पर्धाम्। अपरत्र महिलैकलवर्गे मेडिसन कीज अरीना सबालेंका इत्येते प्रविष्टे अन्त्ये निर्णायके च चक्रे। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी नेतृवर्य सुभाष चंद्र बसोः जन्मजयन्त्यवसरे ह्यः ओडिसा राज्यस्य कटकनगरे आयोजितं समारोह विशेषं संबोधितवान्। प्रधानमंत्री नेतृवर्यस्य जन्मजयन्त्यवसरे पराक्रम दिवस समारोहे दृश्यश्रव्यतन्त्रमाध्यमेन आत्मानं संयोजितवान्। तावत् तेन नेतृवर्यस्य जन्मभूस्थले कटकनगरे जायमानम् आयोजनं महत्वातिशायि प्रतिपादितम्। स्वतन्त्रतान्दोलनक्रमे नेतृवर्यस्य योगदानं सकारत्यज्ञं संस्मरन् प्रधानमंत्री प्रत्यपादयत् यत् नेतृवर्यः सुभाषचन्द्रः ऐशिष्यत् तर्हि नूनं सौविध्यमयं जीवनं स्वकीयं चेतुम् अशक्ष्यत्, परं तेन राष्ट्रार्थं संघर्षपूर्णः मार्गः एव स्वीकृतः इति। वो चाहते तो अंग्रेजी शासन में एक वरिष्ठ अधिकारी बनकर आराम की जिंदगी जीते, लेकिन उन्होंने आजादी के लिए कष्टों को चुना, चुनौतियों को चुना, देश विदेश में भटकना पसंद किया। नेताजी सुभाष कंफर्ट जोन के बंधन में नहीं बंधे। इसी तरह आज हम सभी को विकसित भारत के निर्माण के लिए अपने कंफर्ट जोन से बाहर निकलना है। हमें खुद को ग्लोबली बेस्ट बनाना है। एक्सीलेंस को चुनना ही है। एफिशिएंसी पर फोकस करना है। प्रधानमंत्री प्रोक्तवान् यत् विकसित भारतस्य संकल्पसिद्ध्यर्थं नेतृवर्य सुभाषस्य जीवनम् अस्मदर्थं निरन्तरं प्रेरणाप्रदत्वं भजते। तेन आजाद हिंद फौज इत्येतस्याः नेतृवर्य संघटितायाः सैन्यशक्तेः अभूतपूर्वम् ऐक्यं संस्मार्य सकले अपि देशवासिनः समानमैक्यं राष्ट्रार्थं व्यवहर्तुं विशेषतः अध्यर्थिताः। प्रधानमंत्री सबलम् उद्घुष्टवान् यत् प्रशासनं नेतृवर्यस्य स्मृति मंजूषायाः संरक्षणे सर्वथा तत्परमस्ति। तेन एतस्यां दिशि विहिताः प्रशासन प्रयासाः अपि ख्यापिताः। हमारी सरकार ने 2019 में दिल्ली के लाल किले में नेताजी सुभाष को समर्पित
म्यूजियम का निर्माण किया। उसी साल सुभाष चंद्र बोस आपदा प्रबंधन पुरस्कार शुरू किए गए। 2021 में सरकार ने निर्णय लिया कि नेताजी की जयंती को अब पराक्रम दिवस के रूप में मनाया जाएगा। इंडिया गेट के समीप नेताजी की विशाल प्रतिमा लगाना, अंडमान में द्वीप का नाम नेताजी के नाम पर रखना, गणतंत्र दिवस की परेड में आईएनए के जवानों को नमन करना सरकार की इसी भावना का प्रतीक है। स्विट्जरलैंड देशस्य दावोस इत्यत्र विश्वार्थिकमञ्चस्य वार्षिकोपवेशनस्य अद्य अन्तिमं दिनमस्ति। अत्रावधौ भारतीयनेतारः इंडिया फर्स्ट अर्थात् भारतं प्रथमम् इत्येतं सन्देशम् उपस्थापितवन्तः। एतस्मिन् वैश्विकमञ्चे भारतप्रतिनिधित्वं कर्तुम् अनेके प्रसिद्धाः नेतारः तत्र प्राप्ताः। तेषु च केन्द्रीयमन्त्री अश्विनी वैष्णवः भारतीयोच्चप्रतिनिधिमण्डलस्य नेतृत्वं कुर्वन् अस्ति। विश्वार्थिकमञ्चस्य 55तमम् एतदुपवेशनं जनवरी मासस्य 24 दिनाङ्कम् अर्थात् अद्य यावत् भवेत्। एतस्मिन् क्रमे भारतीयनेतॄणां वैश्विकनिवेशकैः सह उपवेशनं प्रवर्तमानमस्ति। दिल्ल्यां निर्वाचनक्रमे राजनीतिकः संघर्षः तीव्रीभूतः। क्रमेऽस्मिन् उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः गतदिने दिल्ल्यां जनसभाम् अकरोत्। असौ आम आदमी पार्टी इत्येतस्य दलस्य अध्यक्षम् अरविन्द केजरीवालम् आलक्ष्य प्रश्नान् अकरोत्। असौ यमुनानद्याः प्रदूषणविषये केजरीवालं तर्जयन् पृष्टवान्, अपि भवान् यमुनायाम् अवगाहनं कर्तुं शक्नोति इति। दिल्ली निर्वाचनसङ्गरे तावदद्य पुनरपि योगी आदित्यनाथः प्रचारार्थम् अवतरेत्। जेपी नड्डा, अनुराग ठाकुर इत्येतौ समेत्य आप कांग्रेस इत्येतयोः दलयोः मुख्यप्रचारकाः अपि विशेषप्रचारार्थं सन्नद्धाः सन्ति। सर्वाणि अपि दलानि विजयार्थं यथाशक्ति प्रचारकर्मणि संलग्नानि। तावत् विश्वार्थिकमञ्चस्य उपवेशने सहभागितां कर्तुं गतः आन्ध्रप्रदेशस्य मुख्यमन्त्री एन चन्द्रबाबू नायडू इत्यसौ तत्र प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वं प्रशस्तवान्। असौ उक्तवान् यत् प्रधानमन्त्रिणः मोदिनः नेतृत्वे भारतीया कीर्तिः अभिवृद्धा अस्ति, विश्वस्तरे च भारतस्तरः समेधितः अस्ति इति। दावोस इत्यत्र विश्वार्थिकमञ्चोपवेशनात् पृथक् आन्ध्रप्रदेशस्य मुख्यमन्त्री चन्द्रबाबू नायडू इत्यसौ बिल गेट्स इत्येतं सम्मिलितवान्। 95-तमवर्षस्य अनन्तरं बिल गेट्स इत्येतं मिलित्वा आन्ध्रप्रदेशस्य मुख्यमन्त्री प्रसन्नतां प्रकटितवान्। मेलनक्रमे भारते कृत्रिमबुद्धिमत्ता क्षेत्रे निवेशसंवर्धनपरा चर्चा अपि तत्र उभाभ्यां विहिता। विदेशमन्त्री डॉक्टर एस जयशंकरः वाशिंग्टन इत्यत्र एकस्मिन् वार्ताहरसम्मेलने बांग्लादेशस्थितौ चर्चां विहितवान्। एतस्मिन् अवधौ विदेशमन्त्री संसूचितवान् यत् भारतं ट्रम्प प्रशासनेन सह बांग्लादेशे अल्पसंख्याकानां स्थितिमालक्ष्य गहनचर्चां करोति इति। The first question, yes, we had a brief discussion on Bangladesh. I don't think it's appropriate I get into more details. तत्रैव विदेशमन्त्री डॉक्टर एस जयशंकरः पाकिस्तानदेशेन सह व्यापारसम्बन्धविषयके प्रश्ने उक्तवान् यत् गतवर्षस्य अनन्तरं पाकिस्तानदेशेन सह व्यापारसम्बद्धे प्रकरणे कथमपि वार्ता न अभवत्, न च तत्पक्षतः कश्चन वार्ताक्रमः आरब्धः अपि। असौ एतदपि उक्तवान् यत् पाकिस्तानदेशेन सह वाणिज्यं भारतदेशेन कदापि न स्थगितम्, अपि तु 1999-तमे वर्षे एतस्मिन् सम्बन्धे पाकिस्तानप्रशासनेन एव विपरीतः निर्णयः स्वीकृतः आसीत् इति।
इण्डोनेशियादेशस्य राष्ट्रपतिः प्रबोवो सुबियांतो इत्येषः भारतं सम्प्राप्तवान्। विदेशराज्यमन्त्री पाबित्रा मार्गेरिटा इत्यसौ तदीयं भव्यं स्वागतं कृतवान्। अवधेयास्पदमेतत् यत् 76तमस्य गणतन्त्रदिवसस्य स्वावसरे इण्डोनेशिया राष्ट्रपतिः सुबियांतो इत्येषः मुख्यातिथित्वं भजेत। ऐषमः 76क्रमिके गणतन्त्रदिवसावसरे 15 राज्यानाम् अथ 10 प्रशासनिकविभागानां निदर्शनानि कर्तव्यपथे प्रदर्शितानि भवेयुः। ऐषमः निदर्शनविषयः अस्ति सुवर्णमयभारतं रिक्थं विकासः च इति। अथ महाकुम्भसम्बद्धा वार्ता। महाकुंभ समायोजन स्थले प्रयागराजे आगच्छतां श्रद्धालुजनानां संख्या अनारतं वर्धमाना अस्ति। जनवरी मासस्य 13 दिनाङ्कतः समारब्धे महाकुंभे साम्प्रतं यावत् उपदशकोटिसंख्याकाः भक्तिभावसहकृताः संगमतटे पुण्यावगाहनं साधितवन्तः। संगमक्षेत्रे तावत् स्नानावध्यर्थं श्रद्धालुजनानां सौविध्यसमुपकल्पनाय सुरक्षा सुनिश्चयनाय च सहस्रशः सुरक्षाकर्मिणः स्वयंसेवकाः च सन्नद्धाः सन्ति। वस्तुतः 44 वर्षेभ्यः पश्चात् सनातनधर्मस्य सर्वतः पवित्र समायोजनेषु अन्यतमस्य महाकुम्भस्य परिदृश्यम् अत्यन्तं विशिष्टम् अनुभूयमानमस्ति। महाकुम्भायोजनस्थले तीर्थराजे प्रयागराजे भारतीयसंस्कृतेः उज्ज्वलाः प्रतिदर्शाः पदे पदे दृश्यमानाः सन्ति। तत्र नाम श्रद्धालूनां सततम् आगमनं स्यात्, तैः च परमपवित्रे त्रिवेणीतटे विधीयमानं पुण्यावगाहनं स्यात्, कल्पवासगता सुव्यवस्था स्यात्, किं वा संस्कृताश्रितायाः संस्कृतेः निदर्शनं स्यात्। तत्र परं विशेषतः सायङ्कालिकं सभक्ति नीराजनानुष्ठानं महाकुम्भपरिदृश्यम् इतोपि भव्यं कारयत् प्रतिभाति। पश्यन्तु महाकुम्भस्थलीयं नीराजनानुष्ठानदृश्यम् एतत्। डोनाल्ड ट्रम्प इत्येषः संयुक्तराज्य अमेरिकीयः 47 राष्ट्रपतिसंवृत्तपूर्वः। असौ शपथग्रहणात् परं तत्र अनेकमहत्त्वपूर्णविषयैः सम्बद्धेषु आदेशेषु हस्ताक्षरं विधाय जागतिकान् स्पष्टतः सन्दिष्टवान् यत् तदीया कार्यगता प्राथमिकता संयुक्तराज्य अमेरिकादेशस्य सर्वतः रक्षणम् इतोपि अग्रे वर्धापनं च अस्ति इति। तेन राष्ट्रपतिपदस्य समाप्तेः पश्चादेव 21अधिक-2000 जनवरी मासस्य 6 दिनाङ्के जाते हिंसाप्रकरणे दोषित्वेन ख्यापितेभ्यः स्वीयसमर्थकेभ्यः क्षमा अपि प्रदत्ता। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।